की जय। श्री गुरुदत्तादि 8.5 करोड़ मुनिराजों की जय। लघु शम्मी शिखर सद क्षेत्र दौड़गिरी की जय। ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः, ओम नमः सिद्धेभ्यः। श्री वीतरागाय नमः। नमो अरिहंताणं नमो सिन्धाणं नमो आर्याणं नमो उज्जैणं नमो लोय सभ्यसावणं चत्वारि मंगलमर्हन्ता मंगलं सिद्धा मंगलं सा मंगलं केवली वणतो नमो मंगलं चत्वारि लोकोत्तमार्हन्ता लोकोत्तमा सिद्धा लोकोत्तमा सा लोकोत्तमा केवली वणतो नमो लोकोत्तमा चत्वारि शरणं पब्बवजामि रहन्ते शरणं पब्बवजामि सिद्धे शरणं पब्बवजामि साव शरणं पब्बवजामि केवली वणतं नमं शरणं पब्बवजामि। ओम ह्रीं श्री अनादि मूल मंत्रे नमः। सर्वशांतिं तुष्टिं पुष्टिं च कुरु कुरु। ओम नमो अर्हते भगवते भिक्षणा शेष दोष किलमसाय दिव्य तेजोमूर्ते नमः। श्री शांतिनाथ शांतिकराय सर्वविघ्नविनाशनाय सर्वरोगां मृत्युविनाशनाय सर्वपरकृच्छिद्दोपद्वनाशनाय सर्वचामुण्डामरविनाशनाय ओम राम ह्रीं रुमरुनासियाभूषा नमः। सर्वशांतिं तुष्टिं पुष्टिं च कुरु कुरु। ओम द्रुम चुम पट कीटिम कीटिम गाते गाते प्रविघ्नान स्फुटे स्फुटे शेषखंडान कुरु कुरु। परमुद्रां छिन्दे छिन्दे परमंत्रान विन्दे विन्दे चाचा हरुं फट सर्वशांतिं कुरु कुरु। ओम ह्रीं श्रीं क्लीं अरमसियाउषा अनादिविद्यार्णे नमो ओरियंताडमरं सर्वशांतिं कुरु कुरु। ओम आहरां श्रीं आहरुं ओहरुसारा जगदापद्मनाशनाय श्री शांतिनाथाय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय सोक्तरु सत्प्रातिहारमृताय सोक्तरु सत्प्रातिहार सोवन पद्मदाय हमलिवं बीजा सर्वपाद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय सुरपुष्पिष्टि सत्प्रातिहारमृताय सुरपुष्पिष्टि सत्प्रातिहार सोवन पद्मदाय ममलिवं बीजा सर्वपाद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय दिव्यधनि सत्प्रातिहारमृताय दिव्यधनि सत्प्रातिहार सोवन पद्मदाय ममलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय चामरोज्जल सत्प्रातिहारमृताय चामरोज्जल सत्प्रातिहार सोवन पद्मदाय रमलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय सिंहासन सत्प्रातिहारमृताय सिंहासन सत्प्रातिहार सोवन पद्मदाय घमलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय भामंडल सत्प्रातिहारमृताय भामंडल सत्प्रातिहार सोवन पद्मदाय झमलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय दुंदुभि सत्प्रातिहारमृताय दुंदुभि सत्प्रातिहार सोवन पद्मदाय शमलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय छत्रत्र सत्प्रातिहारमृताय छत्रत्र सत्प्रातिहार सोवन पद्मदाय खमलयं बीजा सर्वपद शांतिकराय नमः। सर्वशांतिं कुरु कुरु। ओम ह्रीं श्री शांतिनाथाय प्रातिहाष्ट सहिता बीजष्टमंडल मंडनाय सर्वविघ्न शांतिकराय नमः। सर्वशांतिं कुरु कुरु। तो भक्ति प्रसादात लक्ष्मी परराजगे पदवेष्टोदोपान्दनो दारिद्रोद्भवोपान्दो शौचक्र परचक्रोद्भवोपान्दो प्रचंड पवनालय जलोद्भवोपान्दो शांकिनी डांकनी भूत पिशाच कृतोपान्दो दुर्भिक्षि पार्वद्धिरहेतोपाद्रणमनाश्रमभवतु। श्री शांतिरस्तु सदास्तु समस्तु सदास्तु जयोरस्तु सदास्तु नित्यमारोग्यमस्तु सदास्तु। सर्वेषामस्माकं श्री शांतिधारा पन्नार्जक परिवार श्री राजेश जी, आदित्य जी, भावेश जी, अनीता जी, अनुश्री जी, अद्विती जी, विद्यांश जी, बेबी जी, केयर जी, जबलपुर नवश्य परिवार श्री प्रेमचंद जी, श्रवण कुमार जी, प्रीति जी, प्रतीक जी, अद्विती जी, सनल जी, प्रज्ञा जी, हितार्थ जी, शुभम गारमेंट्स कटनी नवश्य परिवार श्री रोशन लाल जी, आदर्श नगर दिल्ली वालों के स्वास्थ्य लाभार्थ हेमचंद जी, अंगूरी जी, आशीष जी, अर्चना जी, धनवा परिवार बड़ा मलय नवश्य परिवार श्री अर्णत जी के जन्मदिन के अवसर पर पीसी जी, आशा जी, अमित जी, अक्षमा जी, अंकित जी, शिखा जी, आरुषि जी, अनिशी जी, आरव जी, जबलपुर नवश्य परिवार श्रीमती स्नेह जी, महेंद्र कुमार जी, आकाश जी, मनु जी, सोनल जी, शौर्य जी, प्रतीक जी, महिमा जी, भव्यान जी, रोहिणी दिल्ली नवश्य परिवार। श्रीमती शकुंतला जी महेश जी सिटी चेन्नई मिताली जी शुभम जी काला जयपुर जिनन जी ममता जी अनमोल जी भाई जी गंगापाल जयपुर अरुण जी अंजू जी अनुज जी मोक्ष सिटी किशनगढ़ विक्रम जी निधि जी रिदान जी गौरव जी सिटी ग्वालियर नवश्य परिवार सुनील काला जी जयपुर राजस्थान नवश्य परिवार श्री आणिका नगन जी लता जी बेंगलोर नवश्य परिवार नमिता जी प्रज्वल जी बेंगलोर नवश्य परिवार श्री अरहंत जी के स्वास्थ्य लाभार्थ नरेश चंद्र जी बीना जी अभिषेक जी डिम्पल जी अंकुर जी विधि जी भिवानी हरियाणा नवश्य परिवार अजय कुमार राजकुमार जी संजय कुमार जी सुरेश मुकेश महेंद्र प्रवीण समस्त दौड़गिरी नवश्य परिवार पुष्टिरस्तु सदास्तु तुष्टिरस्तु सदास्तु सुखमस्तु सदास्तु अविद्यरस्तु सदास्तु दीर्घायुरस्तु सदास्तु कुलगोत्रधन्दान्नं सदास्तु सद्धर्म श्रीवलायारोग्यस्य अभिवृद्धिरस्तु सदास्तु। ॐ द्रीं श्रीं क्लीं वरं स्याउसा अनाथविद्यार्णे नमोर्यन्ताडमरं सर्वशान्तिं कुरु कुरु स्वाहा। आयुर्वल्लिविलासं सकलसुखफलदृगत्ताशुनल्पं धीरं वीरं गम्भीरं ध्रुपम् आत्मातनुद्वाञ्छितकीर्तनं सिद्धं वृद्धं समृद्धं प्रतयतु तरणे स्फूर्तय दुश्चय प्रतापं कान्तिं शान्तिं समाधिं वितरतु जगतमामुत्तमा शान्तिधारा इत्येतन्मन्त्रेण नवग्रह शान्त्यर्थं गन्धोदग्धारावर्षणं सम्पूजिकानां पित्पालिकानां हितेन्द्रसामान्यतपोधनानां दिशेष्टिरास्यस्य पुरस्य राज्ञा करोतु शान्तिं भगवज्जिनेन्द्र करोतु शान्तिं भगव।